इदानीं कीर्तिशेषाणां मधुसूदन ओझा महाभागानां कश्चन ग्रन्थः अयं शारीरिकविमर्शनात्मकः, यत्र अनेके विषयाः तैः चर्चिताः सन्ति। मम दत्तः विषयः अस्ति यश्च पञ्चमप्रकरणे स्थापितः वर्तते। चतुर्थप्रकरणे च किञ्चित् उल्लेखः दृश्यते। अत्र विचारः अस्ति, यथा पूर्वम् अस्माकं मित्रमणिभिः वेदान्तमीमांसाशास्त्रम् आरम्भणीयं न वा, परस्परविरोधाः तत्परिहारः सर्वोऽपि तैः प्रतिपादितो वर्तते। मम दत्तविषयेषु अस्ति आत्मशास्त्रनिर्वचन उपक्रमः इति। अत्रापि तैः महानुभावैः वेदान्तशास्त्रं मीमांसाशास्त्रम् आरम्भणीयं न वा इति अल्पं स्पृष्ट्वा तदनन्तरम् आत्मशास्त्र आत्मनः विचारार्थं वेदान्तशास्त्रविचारः कर्तव्य एव अपेक्षा अस्ति इति स्पष्टीकृतम्। ब्रह्ममीमांसायां भगवत्पादैः आरम्भसूत्रव्याख्यानावसरे मीमांसाशास्त्रं वेदान्तात्मकं नारम्भणीयम् इति पूर्वपक्षं कृत्वा मध्ये अनुमानप्रयोगः कृतः। शास्त्रम् आरब्धव्यं विषयप्रयोजनवत्वात् भोजनवत्, एवञ्च शास्त्रम् आरब्धव्यं विषयप्रयोजनवत्वात् इति हेतोः विषयप्रयोजनवत्वसाधनार्थं बन्धनिवर्तकज्ञानहेतुत्वरूपहेतुः प्रदर्शितः। एवञ्च शास्त्रं प्रयोजनवत् बन्धनिवर्तकज्ञानहेतुत्वात् रज्जुरियम् इत्यादि वाक्यवत् इति प्रयोगः कृतः। बन्धनिवर्तकत्वं ज्ञानस्य कथम् इति निरूपणीयं चेत् बन्धस्य अध्यस्थत्वं वक्तव्यं। बन्धः नित्यश्चेत् ज्ञाननिवर्त्यत्वं बन्धे भवितुं नार्हति। तस्मात् बन्धः ज्ञाननिवर्त्यः अध्यस्तत्वात् रज्जुसर्पवत् इति अनुमानत्रयेण मीमांसाशास्त्रस्य आरम्भणीयत्वं प्रतिपादितम्। तद्वदेव प्रकृतेऽपि आरम्भे एव तैः वेदान्तमीमांसाशास्त्रम् आरम्भणीयं चेत् तस्मिन् शास्त्रे विषयीभूतः आत्मा ब्रह्म तद्विषयकं चिन्तनं कर्तव्यम्। स च आत्मा कतिविधः इति ज्ञातव्यः। तद्विषयकं शास्त्रं चिन्तयितुं शक्यते इत्यतः हेतोः आत्मब्रह्म
ಶಾಸ್ತ್ರ ಬ್ರಹ್ಮ ಭೇದಾತ್ ಮೀಮಾಂಸ್ಯ ಬ್ರಹ್ಮಣೋ ದ್ವೈವಿಧ್ಯಂ ಇತಿ ಪ್ರಥಮಂ ಸೂತ್ರಂ ತೈಃ ಕಥಿತಂ ವ್ಯಾಖ್ಯಾತಂ ಚ ತತ್ರೈವ ಅಥಾತೋ ಬ್ರಹ್ಮ ಜಿಜ್ಞಾಸಾ इति प्रथमं सूत्रं यद्वर्तते तत्र ब्रह्म जिज्ञासितव्यं तर्हि किं लक्षणकं ब्रह्म इति चेत् जन्माद्यस्येतः इति तद्ब्रह्मणः लक्षणं प्रतिपाद्य लक्षणप्रतिपादनार्थं प्रमाणम् अपेक्षितमिति कृत्वा शास्त्रयोनित्वाधिकरणं शास्त्रयोनित्वादिति सूत्रेण प्रतिपादितम् एतत्त्रयमपि प्रतिज्ञासूत्रम् इति कथ्यते तैः एवञ्च सूत्रत्रयेण तावत् ब्रह्मणः परामर्शः अवश्यं कृतः तथापि ब्रह्मणः प्रतिपाद्यकं यत् शास्त्रं वर्तते अर्थात् शास्त्रेण प्रतिपाद्यं ब्रह्म प्रतिपादकं यत् शास्त्रं वर्तते प्रतिपाद्यस्य प्रतिपादकस्य च अभेदात् आत्मना सह आत्मानुबन्धस्य रूपस्य शास्त्रब्रह्मणः अपि मीमांसा कर्तव्या एव चिकीर्षिता एव इति तैः प्रतिपादितम् एवञ्च आत्मब्रह्म शास्त्रब्रह्म इति द्वयम् उक्त्वा शास्त्रप्रतिपादितं ब्रह्म जिज्ञासितव्यं चेत् शास्त्रेऽपि जिज्ञासा कर्तव्या शास्त्रमपि प्रतिपादितं वर्तते इति तैः स्पष्टीकृतम् तन्निरूपणावसरे ब्रह्म तावत् आत्मशब्दार्थः यः वर्तते सः त्रिविधः इति तैः प्रतिपाद्यते यथा अद्वैतिभिः चातुर्विध्यं कुत्रचित् प्रतिपादितं चित्त्रैविध्यं प्रतिपादितं चिद्वयं प्रतिपादितं कदाचित् चिदेकत्वं प्रतिपादितम् उपाधिवशात् चातुर्विध्यं त्रैविध्यं द्वैविध्यं वा तद्वदेव अत्रापि अयमात्मा तावत् त्रेधा विज्ञायते इत्युक्त्वा निर्धर्मकं ब्रह्म शुद्धम् एकम् सर्वधर्म उपपत्तिपूर्वकं विद्यमानं माया शबलितम् ईश्वर संज्ञकं द्वितीयम् जीव संज्ञकं तृतीयम् इति स्पष्टीकृतम् यत्र सर्वधर्मोपपत्तेश्च इति सूत्रेण सर्वज्ञत्वादिकं यथा ब्रह्मणः उपपद्यते विवर्तत्वेन रूपेण तद्वत् अत्रापि सर्वधर्मा कश्चित् माया प्रमितः विश्वशरीरः पुरुषः ईश्वरः निर्धर्मक भिन्नः कश्चन द्वितीयः सर्वधर्म उपपन्नस्य तस्य ईश्वरस्य अंशभूतः अपरः जीवः योगमाया वशात् मायायां वा अंतःकरणे वा प्रतिबिम्बतः जीवसंज्ञकः इति आत्मत्रैविध्यं तैः स्पष्टीकृतम् ईश्वरस्य अंतर्भूतः एवं जीवस्य अंतर्भूतः कश्चन एक एव निर्धर्मकः अन्यः भिन्नः कश्चन उपलभ्यते तस्मात् केवलः आत्मा एकः ईश्वरात्मा द्वितीयः जीवात्मा तृतीयः इति
त्रिविधः ब्रह्मशब्दार्थः आत्मशब्दार्थः इति तैः स्पष्टीकृतम्। तत्रैव शास्त्रविषयाः केचन चर्चिताः, तेषु ब्रह्मसूत्रादिषु अनुपलभ्यमानाः व्याख्याने तु अस्पृष्टाः केचन विषयाः एतैः स्पष्टीकृताः वर्तते। एतेषां ज्ञानशैली वा अथवा विचक्षणबुद्धिर्वा तस्य कारणं स्यात्। तस्यैव आत्मनः त्रयः भावाः सन्ति, त्रीणि तन्त्राणि सन्ति, त्रीणि वीर्याणि सन्ति, त्रीणि शास्त्राणि इति एते चत्वारः अनुबन्धाः इति कथ्यते। तद्विषये कः भावः आत्मनः इत्युक्ते लौकिक उदाहरणेन वयं पश्यामश्चेत् ये जीवात्मानः भवन्ति मनुष्याः, तेषु केचन शान्तस्वभावाः भवन्ति, केचन वीरभावाः वीरस्वभावाः भवन्ति, केचन ज्ञानस्वभावाः भवन्ति, ज्ञानयुक्ताः सत्त्वप्रधानाः भवन्ति। तद्वदेव शान्तभावः कश्चन वीरभावः कश्चन इति आत्मनः त्रयः भावाः ज्ञानादिरूपेण। अयमेव आत्मा उपनिषदुक्तरीत्या ज्ञानमयः वाङ्मयः प्राणमयः मनोमयः भवति। अस्माकं संप्रदाये पञ्चकोशाः प्रदर्शिताः उपनिषदुक्तरीत्या, परन्तु एतैः वाङ्मयः प्राणमयः मनोमयश्च अयम् आत्मा इति अयं पक्षः स्वीकृतः। कुतः इत्युक्ते आत्मा तावत् ज्ञानमयः भवति, आत्मा तावत् कर्ममयः भवति, आत्मा तावत् अर्थ आकांक्षी च भवति। लोकमर्यादा इत्यपि एवञ्च ज्ञान कर्म अर्थ भेदात् त्रीणि तन्त्राणि वर्तन्ते। आत्मनः तत्प्रतिपादकानि उद्बोधकानि नाम अर्थस्य तन्त्रस्य उद्बोधकानि त्रीणि वीर्याणि भवन्ति। ब्रह्म क्षत्रिय विट् इति वीर्यत्रयम्। तत्र प्रथमं वीर्यं भवति ब्रह्मवीर्यम् इति नाम्ना प्रसिद्धम्। ज्ञान औपायिकं वर्चलक्षणं ब्रह्मवीर्यम्। यः मोक्षार्थं प्रयतते कामयते च तदर्थम् उपासनादिकम् अनुतिष्ठति, तस्य ब्रह्मवीर्यम् अपेक्षितम् अस्ति। एवञ्च ब्रह्मवर्चः इति तत्र तत्र श्रुतिषु उल्लेखः दृश्यते उपनिषदु। तदेव ब्रह्मवीर्यम्। द्वितीयम् अस्माभिः दैनन्दिनजीवने वा यत् साहसादिकम् अनुष्ठीयते तत्साहसस्य अपेक्षितम् उत्साहलक्षणं क्षत्रवीर्यं क्षात्रधर्मः इति च तदपि आत्मनः एव। एवञ्च ब्रह्मवर्चसं ब्रह्मवीर्यं ब्रह्मवर्च स्वरूपं तत्। द्वितीयं क्षात्रवीर्यं, तृतीयं वित्य संचय औपैकं संग्रहलक्षणं विट्वीर्यम्। विट् ब्राह्मणवीर्यं ज्ञानवीर्यं संग्रहण क्रियते अस्माभिः।
अर्थसंग्रहः क्रियते, धर्मसंग्रहः क्रियते, पुण्यसंग्रहः क्रियते। एतस्य सर्वस्यापि मूलभूतं कारणं भवति वीर्यम् इति। वस्तुतः श्रुतिषु अन्यत्र पञ्चवीर्याणि कथितानि, तथापि इदं वीर्यत्रयं प्रसिद्धम् इति आत्मनः विषये वीर्यत्रयमपि तैः प्रतिपादितं वर्तते। वस्तुतः आत्मनः त्रैविध्यकथनात् पूर्वम् एकं सत् सदैव इदमग्र आसीत् इति श्रुतिः सर्वस्यापि मूलकारणीभूतं यत् सद्वर्तते तत् श्रुत्या प्रतिपादितं निर्धद्मकं सत्स्वरूपम्। तदेकं सतेव तच्छ्रेयोभूतम् असृजत क्षत्रम्। क्षात्रधर्मः तस्यापि मूलं कारणं ब्रह्मैव। क्षत्रस्य योनिः हेतुः कारणं ब्रह्म। वस्तुतः क्षत्रियः वा भवतु क्षात्रो वा भवतु राजा भवति, सः पालकः, सः परमतां गच्छति। तथापि अन्ते गमनं क्षात्रं वा भवतु विद्वा भवतु ब्रह्मण्येव लीनतां गच्छति, लयं प्राप्नोति। तस्मात् यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्ति अभिसंविशन्ति तद्विजिज्ञासत्वा तत्रैव लयमपि प्राप्नुवन्ति। तद्वदेव क्षात्रं वा भवतु वैप्रिं वा भवतु सर्वमपि तत्रैव लीनतां गच्छति। तस्मादेव एतस्माद् आत्मन आकाशात् सम्भूतः आकाशाद् वायुः इत्यादि क्रमेण सर्वेपि गणाः ये वेदोक्ताः ते अपि तस्मादेव सृष्टाः वर्तन्ते। अस्माभिः अष्टौ वसवः उच्यन्ते वेदे, अष्टौ देवावसवः सोम्यासः इति। 12 आदित्याः वर्तन्ते, 11 रुद्राः वर्तन्ते, विश्वे देवाः मरुतः सर्वाः अपि देवताः अस्मादेव उत्पन्नाः। तस्मात् तदेव ब्रह्म सर्वेषामपि कारणम्। तत्र वेदाः अपि समुत्पन्नाः, वर्णाः अपि समुत्पन्नाः। तर्हि वर्णेषु अन्तिमः यः वर्णः वर्तते शूद्रवर्णः, सः तस्मात् नोत्पन्नः इत्युच्यते। कुतः इति अग्रे तैरेव निरूप्यते। तदेव ब्रह्म क्षत्रं विट् शूद्रः इति। एकैकस्य अपि छन्दसः सकाशात् वर्णाः उत्पन्नाः। तस्मात् छन्दोत्रयं प्रसिद्धं वर्तते। तस्मात् उत्पन्नानामेव त्रयाणां वर्णानां नियमाः वर्तन्ते। शूद्रस्य नियमः नास्ति। यथोक्तकामी भवति सः, यथोक्तभोक्तापि भवति, परन्तु एतेषां त्रयाणां तावत् नियमाः सन्ति। तादृश नियमानुसारेणैव पालनं पोषणं भोक्तृत्वम् इत्यादिकं वर्तते। तस्मात् शूद्रस्तु कामचारी कामभक्षः अच्छन्दत्वात् इति लिखितम्। नाम गायत्र्या ब्राह्मणं निरवर्तयति, दृष्टुभा राजन्यः राजा, जगत्या वैश्यः,
केनचित् छन्दसा शूद्रः न जात इति कृत्वा तस्य कुत्रापि नाधिकारः, सः कामचारी कामभक्षः इत्युच्यते। एतस्य त्रयस्यापि वर्णस्य वीर्यं यद्वर्तते छान्दसं वीर्यं तत् प्रसिद्धं छान्दसं वीर्यं शूद्रस्य नास्ति इति कृत्वा त्रीण्येव वीर्याणि इति मन्तव्यम् इति कश्चन विचारः श्रुतौ प्रसिद्धः उपनिषत्सु क्रोडीकृत्य सम्पादितः एतैः। शास्त्रमपि पूर्वमेव उक्तम् आत्मब्रह्म शास्त्रब्रह्म इति। शास्त्रं श्रुतिशास्त्रं स्मृतिशास्त्रं विज्ञानशास्त्रम् इति शास्त्रत्रयम्। तत्र श्रुतिशास्त्रं तावत् निर्धर्मक आत्म प्रतिपादकं, तद्वदेव उपनिषन्नामकं वेदान्तशास्त्रम् उपनिषश्रुतिः। अन्यानि यानि दर्शनानि ऋषिभिः प्रोक्तानि वर्तन्ते नाम दर्शनानि स्मृतिः इति त्रयम्। तदपेक्षया यथा वेदान्तिभिः प्रस्थानत्रयम् इति या व्यवस्था कृता वर्तते, श्रुतिस्पर्धा प्रस्थानं स्मृतिप्रस्थानं सूत्रप्रस्थानमिति, एतैः एतत्त्रयं शास्त्रे अन्तर्भावयित्वा ब्रह्ममीमांसा शास्त्रस्य विज्ञानशास्त्रत्वं तथा गीताशास्त्रस्य गीताविज्ञानम् इति नाम्ना अवान्तरव्यवस्था कृता वर्तते। यतोहि तत्र कारणं किम् इत्युक्ते वेदशास्त्रं वा वेदान्तशास्त्रं वा भवतु अथवा दर्शनानि वा भवन्तु, यदि ऋषिभिः दृष्टानि तत्त्वानि तावत् यथावत् प्रतिपादितानि, तेषां प्रतिपादितानां विषयाणां विज्ञानतत्त्वद्वारा अथवा संदेह निवारणार्थं वा कश्चन ग्रन्थः अस्ति चेत् सः ग्रन्थ एव गीताशास्त्रम् एवमेव विज्ञानशास्त्रम्। अर्थात् तेषाम् अभिप्राये यत् सूत्रप्रस्थानं वर्तते, गीताप्रस्थानं वर्तते, तत् विज्ञाननाम्ना प्रसिद्धम् इति विभागः तेषाम्। तैरेव तत्र कथितं स्मृतिप्रस्थानम् अथवा स्मृतिशास्त्रम् श्रुतिः यद्वर्तते उपनिषत् तद् अनुसारेण गच्छति दर्शनशास्त्रं स्मृत्यात्मकम्। तत् प्रत्यक्षात्मकम् इत्युच्यते। यतोहि ये मन्त्रद्रष्टारः सन्ति तैः सर्वेपि विषयाः स तपोद्वारा साक्षात्कृताः वर्तन्ते, प्रत्यक्षीकृताः वर्तन्ते। अतः ते स्वप्रमाणकाः भवन्ति। तदनुसारेण यत् दर्शनशास्त्रं वर्तते आर्षेयं तत् श्रुत्यनुसारी गच्छति। तद्भिन्नं ब्रह्ममीमांसाशास्त्रं गीताशास्त्रं च विज्ञानशास्त्रम्। दर्शनशास्त्रं तावत् जन्माद्यस्यतः शास्त्रयोनित्वात् इति शास्त्रद्वयसारस्येन
आत्मानं निरूपयति यद्यपि यान्नि वेद श्रुत्यादीनि गीतापेक्षया दर्शनशास्त्रापेक्षया विज्ञानापेक्षया पूर्वं निबद्धानि चेदपि गीताशास्त्रम् अथवा एतद् विज्ञानशास्त्रम् शास्त्रापेक्षया मूर्धस्थन्यस्थानम् आरोहति न तु दर्शनशास्त्रम् अन्यत्। एवञ्च विज्ञानशास्त्रे अन्तर्भूतं गीताख्यं वा पूर्वोक्तं वा द्वयं भिन्नप्रस्थानत्वेन तैः अङ्गीक्रियते। सर्वाण्यपि शास्त्राणि आत्मतत्त्वप्रतिपादकान्येव भवन्ति। दर्शनशास्त्र मीमांसशास्त्रयोः प्रतिपत्तिवैचित्र्यादपि मीमांसाशास्त्रस्य गीताशास्त्रस्य विज्ञानशास्त्रत्वमस्ति। केचन अद्यतनमीमांसाशास्त्रस्यैव वेदान्तशास्त्रत्वं वदन्ति, तथापि गीतायाम् अनेके नूतनाः विषयाः स्पष्टीकृताः ये पामराणां शास्त्र अध्ययनेन अवगन्तुम् अशक्याः। इदमित्थम् इति आत्मस्वरूपं गीताशास्त्रे प्रतिपादितं, युक्तिः अपि प्रतिपादिता वर्तते इति अनेके श्लोकाः तैः उद्धृताः सन्ति। ते सर्वेपि गीतायां विद्यमानं वैशिष्ट्यं प्रतिपादयन्ति, गीतायाः विज्ञानपक्षत्वम् अङ्गीकुर्वन्ति इति अनेके श्लोकाः तैः उद्धृताः सन्ति।